नास्ति, बहवः न सन्ति। इदानीं स्मृतिः पंचसु वृत्तिषु एषा अन्तिमा वृत्तिः स्मृतिः। सूत्रम् अस्ति अनुभूत विषय असंप्रमोषः स्मृतिः। अनुभूत विषयासंप्रमोषः असंप्रमोषः स्मृतिः। अनुभूतस्य विषयस्य असंप्रमोषः। संप्रमोषः इति शब्दस्य अर्थः मूलतः अर्थः अस्ति चौर्यम् इति। असंप्रमोषः नाम अचौर्यम् इति स्थितम्। तस्य तात्पर्यार्थः अस्ति असंप्रमोषः नाम यथावत् अवस्थानम् उपस्थितिः असंप्रमोषः। अनुभूतस्य विषयस्य यथावत् चित्ते एव अवस्थानम् असंप्रमोषः उपस्थितिः स्मृतिः इत्युच्यते। सामान्यतया अन्यान्य शास्त्रेषु संस्कारमात्र जन्यं ज्ञानं स्मृतिः इत्युच्यते, किन्तु अत्र किञ्चित् भिन्नं लक्षणं दृश्यते। अनुभूत विषय असंप्रमोषः स्मृतिः इति। एषा स्मृतिः अन्तिमा चित्तवृत्तिः पंचसु। इदानीम् अस्य अर्थविस्तरं दर्शयति भाष्ये। किं प्रत्ययस्य चित्तं स्मरति आहोस्वित् विषयस्य इति। चित्तं प्रत्ययस्य स्मरणं करोति वा अथवा विषयस्य स्मरणं करोति वा। प्रत्ययः नाम बोधः, ज्ञानं बोधः। विषयः नाम तत् ज्ञानस्य विषयभूतः पदार्थः। चित्तं स्मरति नाम कस्य स्मरणं करोति। प्रत्ययस्य स्मरति आहोस्वित् विषयस्य इति प्रश्नः पूर्वम्। ग्राह्योपरक्तः प्रत्ययः ग्राह्यग्रहणोभयाकार निर्भासः तथा जातीयकं संस्कारम् आरभते। सः संस्कारः स्वव्यञ्जनकाञ्जनः तदाकारामेव ग्राह्यग्रहणोभयात्मिकां स्मृतिं जनयति। संस्कारः एव स्मृतिं जनयति इति अत्र भाष्ये उक्तमस्ति। ग्राह्योपरक्तः प्रत्ययः ग्राह्यग्रहणोभयाकार निर्भासः तथा जातीयकं संस्कारम् आरभते। ग्राह्यः नाम घटादि पदार्थः। विषयः ग्राह्यः नाम विषयः घटादि पदार्थः भवति। ग्राह्योपरक्तः प्रत्ययः अर्थात ग्राह्ये उपरक्तः ग्राह्याकारेण परिणतः इंद्रिय प्रणालिकया ग्राह्यदेशं गत्वा तत्तद् आकृत्या परिणतः। प्रत्यय नाम बुद्धिबोधः। ग्राह्यग्रहणोभयाकार निर्भासः। अत्र ग्राह्यं नाम विषयः पदार्थः, ग्रहणं नाम पदार्थस्य अनुभवः। ग्रहण शब्दस्य अर्थः
ग्रहणं नाम अत्र ग्रहणक्रिया नास्ति। हिंदी मध्ये होने भाषित होने वाला विषयानुभव, विषयानुभवः, अनुभवः इत्यर्थः। ग्रहणम् अत्र अनुभवः। तर्हि प्रत्ययः कीदृशः अस्ति इति चेत् ग्राह्याकारेण अनुभवाकारेण च प्रत्ययः एव तिष्ठति। बुद्धिबोधः एव पूर्वं ग्राह्याकारेण परिणतः सन् पुनः बुद्धौ अनुभवाकारेण तिष्ठति। घटानुभवः अत्र तिष्ठति। अनुभवः अपि ज्ञानात्मकः एव, प्रत्ययात्मकः एव सः। ग्राह्य ग्रहण रूप उभयाकार निर्भासः तत् आकारद्वयेन निर्भासते अभिव्यक्तो भवति इति। उभयाकार निर्भासः प्रत्यय ग्राह्य ग्रहणोभयाकार निर्भासः प्रत्ययः। प्रत्ययः अत्र किं करोति? तथा जातीयकं संस्कारम् आरभते। तथा जातीयकं नाम ग्रहण ग्राह्योभयाकारकं संस्कारम् आरभते। तथा जातीयकं नाम तादृशं, तथा विधं, तादृशमेव संस्कारम् उत्पादयति। आरभते नाम उत्पादयति। तथा जातीयकं संस्कारम् आरभते अर्थात पदार्थस्य ग्रहणं यदा बुद्ध्या क्रियते तत्र प्रक्रिया इत्थं पदार्थः प्रत्यक्षतः पुरस्तादस्ति। तत्र इन्द्रियप्रणालिकया बुद्धेः बोधशक्तिः प्रत्ययः पदार्थाकारेण परिणतो भवति। तद्बलेन बुद्धौ पदार्थस्य ज्ञानात्मक अनुभवः, संवेदनात्मक अनुभवः सिद्धो भवति। अरे एतत् ग्राह्य शब्देन उच्यते। घटः ग्राह्यः, अनुभवः ग्रहणम्। अयम् अनुभवः किं करोति? न एषः प्रत्ययः किं करोति? सः प्रत्ययः तथा जातीयकं संस्कारम् आरभते। तथा जातीयकं नाम तथाविधं तादृशं संस्कारम् आरभते, उत्पादयति। तर्हि संस्कारः कीदृशः इति चेत् घट आकारः अपि च घट अनुभवः इत्येतत् आकारद्वययुक्तः संस्कारः तत्र आरभ्यते इत्यर्थः। संस्कारे घटः इति ग्राह्यवस्तुऽप्यस्ति, अनुभवः अप्यस्ति। संस्कारे उभयाकार निर्भासः अयं बुद्धिबोधः प्रत्ययः। सः स्वतुल्यमेव संस्कारम् आरभते। तथा बुद्धेः बोधशक्तिः ग्राह्याकारेणापि अत्र स्थिता, ग्रहणाकारेण अपि स्थिता इति। बुद्धिबोधशक्तेः आकारद्वयं समानन्यायेन तादृशेन प्रत्ययेन उत्पन्नः कश्चित् संस्कारः तत् आकारद्वयात्मकः इति अत्र आशयः। स्मृतौ अपि आकारद्वयमस्ति। यतोहि स्मृत्युत्पादकः बुद्धिप्रत्ययः आकारद्वयात्मकः। सः संस्कारः कीदृशः? स्वव्यञ्जनकाञ्जनः। जगति स्थितः सर्वोऽपि संस्कारः स्वव्यञ्जनकाञ्जनः एव। स्वव्यञ्जनकं नाम स्व उद्बोधकपदार्थः। संस्कारस्य उद्बोधकपदार्थः स्वव्यञ्जनकः। स्वव्यञ्जनकेन अञ्जनम् अभिव्यक्तिः यस्य अस्ति सः। तर्हि कश्चित् संस्कारः, यथा भयसंस्कारः। भयसंस्कारः कीदृशः? सः स्वव्यञ्जनकाञ्जनः। स्वव्यञ्जनकाञ्जनः नाम कः अर्थः? स्वस्य अभिव्यञ्जक पदार्थे प्राप्ते यः अभिव्यक्तो भवति। भयसंस्कारः अभिव्यक्तो भवति कदा? भय उद्बोधक पदार्थः पुरस्तादस्ति चेत्।
अर्थात स्वाभिव्यंजक पदार्थ पुरस्तादस्ति चेत भय संस्कारः अभिव्यक्तो भवति। तर्हि सर्वोपि संस्कारः स्वव्यंजनकाञ्जनः व्यंजक पदार्थे प्राप्ते सति अभिव्यक्तिशीलाः, अन्यथा न अभिव्यज्यन्ते। भयमिदानीम् अस्माकं नास्ति, यतोहि उद्बोधक सामग्री नास्ति। उद्बोधक सामग्र्यां सत्यां संस्कारः उद्बुद्धो भवति। सः संस्कारः स्वव्यंजनकाञ्जनः स्वव्यंजनक पदार्थे प्राप्ते सति अभिव्यक्तिशीलः अयं संस्कारः किं करोति? स्मृतिं जनयति। अस्य कार्यं स्मृत्युत्पादनम्। स्मृत्युत्पादनम् अस्य कार्यम् अस्ति। स्मृतिरपि कीदृशी? ग्राह्य ग्रहणोभयात्मिका स्मृतिः। ग्राह्यात्मिका स्मृतिः, ग्रहणात्मिका स्मृतिः। ग्राह्यः विषयः, ग्रहणं तदनुभवः। उभयात्मिका स्मृतिः उत्पद्यते। संस्कारेण स्मृतिरुत्पद्यते इत्येव पुनः अन्ततः स्थितं। सर्वेषु शास्त्रेषु एवमेव अङ्गीकृतमस्ति। संस्कारात् यत् ज्ञानम् उत्पद्यते चित्ते तस्य नाम स्मृतिः इति। प्रायः अधिकाधिकम् अस्माकं ज्ञानं स्मृत्याकारेणैव तिष्ठति। इतः पूर्वस्मिन् क्षणे यत् ज्ञानमर्जितम् अस्माभिः तस्य आकृतिः का अस्ति? संस्कारः। पंडितानां महत् पाण्डित्यं यद् भवति बुद्धौ, तस्य का आकृतिः? स्मृतिः। कण्ठपाठः क्रियते चेत् आकृतिः का? स्मृतिः। तस्य इतः पूर्वक्षणपर्यन्तम् अनुभवः अथवा बुद्धेः ग्रहणं यत् जातमस्ति तस्य सर्वस्यापि संस्काररूपेणैव स्थितिः। तस्य सर्वस्य स्मृत्याकारेणैव अनुभूतिर्भवति परवर्तिनिकाले। स्मृत्याकारेण न तिष्ठति चेत् अस्माकं कार्यं व्यर्थम्। कण्ठपाठः मया कृतः किन्तु किमपि न स्फुरति मनसि इति चेत् संस्कारकार्यं सम्यक् न जातमस्ति इति कारणेन स्मृतिर्नास्ति चेत् अध्ययनकार्यं निष्फलम्। परीक्षालेखनकाले साहाय्यं केन क्रियते? स्मरणेन खलु क्रियते। यदि स्मरणं न भवति तर्हि किम्? तस्मात् स्मृतेः महत् स्थानमस्ति। अतः प्राचीनग्रन्थेषु स्मृतिशब्दः ज्ञानार्थे प्रयुज्यते। स्मृतिशब्दः केवलं स्मरणं याद करना तावानेव अर्थः नास्ति। स्मृतिर्ज्ञानम्। अर्जुनेन उक्तं खलु अन्ते, तव मोहः नष्टः कच्चित्? प्रश्नं कृतवान् कृष्णः। अर्जुनेन किमुक्तम् अन्ते? नष्टो मोहः स्मृतिर्लब्धा। स्मृतिर्लब्धा नाम याद आ गया न अर्थः। अरे बोधः जातः। स्मृति ही ज्ञानम्। स्मृतिर्लब्धा। आहार शुद्धौ सत्त्वशुद्धिः, सत्त्वशुद्धौ ध्रुवा स्मृतिः। पश्यन्तु, स्मृतिशब्दः प्रयुक्तः। तस्मात् स्मृतिः शुद्धा स्यात्, स्मृतिशक्तिः शुद्धा स्यात्। वृद्धानां स्मृतिशक्तिः नष्टा भवति, स्मरणं न भवति। भवान् कः, किं नाम भवतः? एतत् नाम विस्मृतम् इति वार्धक्यकाले भवति। स्मृतिहीनता भवति चेत् ज्ञानशक्तिः नष्टा इत्यर्थः। तस्मात् स्मृतेः महत् स्थानमस्ति। ग्राह्य ग्रहणोभयात्मिकां स्मृतिं जनयति अयं संस्कारः। तत्र ग्रहणाकारपूर्वा बुद्धिः, ग्राह्याकारपूर्वा स्मृतिः। एवं वक्तुं शक्यं। बुद्धिः स्मृतिः। विषयस्य ग्रहणकाले बुद्धिः। भट्टतौतः श्लोकम् उक्तवान्, भवद्भिः तत् लेखितुं शक्यमस्ति। एषः अभिनवगुप्तस्य गुरुः अस्ति।
अभिनवगुप्तपादानां गुरुतः कञ्चित् श्लोकम् उक्तवान्। स्मृतिः स्मृतिः व्यतीतविषया मतिरागामि गोचरा। स्मृतिः व्यतीतविषया मतिः आगामि गोचरा। स्मृतिः व्यतीतविषया मतिरागामि गोचरा। बुद्धिस्तात्कालिकी ज्ञेया। बुद्धिः तात्कालिकी ज्ञेया। प्रज्ञा त्रैकालिकी मता। भट्टतौतस्य अयं श्लोकः। अभिनवगुप्तस्य अयं गुरुः। एषः अत्र बहु सम्यक् उक्तवान्। प्राचीनानाम् अवधारणा इत्थमेव अस्ति। स्मृतिर्नाम भूतकालिकी व्यतीत विषय बुद्धिः स्मृतिः। मतिः आगामि गोचर। मतिः बुद्धिः या अस्ति सा मतिः ऊहशक्तिः इत्युच्यते। आगामि गोचर भविष्यत्कालीन ज्ञानवती आलोचनात्मिका अस्ति सा। बुद्धिः तात्कालिकी ज्ञेया। बुद्धिर्नाम वर्तमानकालिकी। तत्काले यत् ज्ञानं यः अनुभवः चित्ते जायते तस्य नाम बुद्धिः। बुद्धिर्नाम ग्रहणशक्तिः। बुध्यते अनया पुरुषः इति बुद्धिः इति करणे क्तिन् प्रत्ययः कृतः अस्ति। तत्तत् काले तत्तत् वर्तमानकाले यत् ज्ञानं भवति तत् सर्वं बुद्धिकार्यम्। प्रज्ञा त्रैकालिकी मता। एवं स्मृतिः मतिः बुद्धिः एवं परिकल्प्य अत्र सर्वत्रापि साधारणतया किम् अस्ति? कॉमन् एकः अंशः कः इति चेत् तत् केवलं ज्ञानम्। ज्ञानाकारः अत्र साधारणः अंशः। तस्य ज्ञानस्य नाम प्रज्ञा। ज्ञानशक्तिः प्रज्ञा। तदेव अत्र प्रत्ययः कथयन् अस्ति। प्रत्ययः तत् अतः प्रज्ञा त्रैकालिकी मता। सा प्रज्ञाशक्तिः या अस्ति त्रिषु कालेषु अपि प्रज्ञा त्रैकालिकी मता। इतः परं कथयति प्रज्ञा नवनवोन्मेषशालिनी प्रतिभा मता। एषा या प्रज्ञा अस्ति अर्थात एतत् ज्ञानत्रयं धारयन्ती प्रज्ञा एषा। एषा प्रज्ञा यदा नवनवार्थम् उत्पादयति नूतन अर्थम् उत्पादयति तदा तस्याः प्रज्ञायाः एव नामधेयं प्रतिभा। प्रतिभा स्फुरणशक्तिः। प्रत्यभिज्ञा शैव दर्शनम् इत्यस्ति तत्रापि प्रतिभा इति आगच्छति। तस्मात् ते प्रतिभाशक्तेः महत् स्थानं प्रदत्तवन्तः। प्रज्ञा त्रैकालिकी मता। किन्तु सर्वस्य अस्य च संग्रहस्थानं स्मृतिः। एतस्य अंतःकरणस्य वृत्तेः नाम केषुचित् स्थानेषु चित्तम् इत्यप्युच्यते। चित्तं नाम स्मरणाकारः। एवमत्र ग्रहणाकारपूर्वा बुद्धिः। ग्रहणाकारः नाम अनुभवाकार प्रधानतया बुद्धिस्तिष्ठति। तो हि अनुभव समकाले प्रज्ञाशक्तेः नाम बुद्धिः। योगशास्त्रे एवमेव अस्ति। ग्राह्याकारपूर्वा स्मृतिः। किन्तु स्मरणकाले विषयस्य साक्षात् स्मरणम् अनुभवः न। अनुभूतस्य संस्कारस्य बलात्
पुनः केवलं स्मरणं, स्मरणकाले किं भवति, विषयाकारमात्रम्। तस्मात् ग्राह्याकारपूर्वा स्मृतिः इति विभागं प्रदर्शयति। भट्टतौतेन तत् एतत् बहु सम्यक् उक्तमस्ति। स्मृतिः पूर्वा, पूर्वा नाम प्रधाना इत्येव तात्पर्यार्थः। ग्रहणाकार पूर्वा बुद्धिः, ग्रहणाकार प्रधाना बुद्धिः, ग्राह्याकार पूर्वा स्मृतिः। सा च द्वयी, सा नाम स्मृतिः, सा च स्मृति द्वयी द्विविधा। स्मृतिस्तु द्विविधा अस्ति इति वदति। भावितस्मर्तव्या च अभावितस्मर्तव्या च। भावितस्मर्तव्या, अत्र स्मर्तव्य शब्दस्य अर्थः स्मरण विषयः, स स्मर्तव्यः। स्मर्तव्यः यत्र भावितः, भावितः नाम कल्पितः। स्मर्तव्यः विषयः यत्र केवलं कल्पितः अस्ति, सा स्मृतिः भावितस्मर्तव्या। स्मर्तव्यः अर्थः विषयः यत्र कल्पितः नास्ति, स्वाभाविकः अस्ति, तत्र अभावितस्मर्तव्या इति वदति। तर्हि भावितस्मर्तव्या स्मृतिः कीदृशी भवति? उदाहरणं दर्शयति। स्वप्ने भावितस्मर्तव्या, पक्का स्वप्ने भावितस्मर्तव्या स्मृतिः। स्वप्ने यत् स्मरणं भवति तत् पूर्णतया केवलं संस्कारस्य एव कार्यम् इति कारणात् तत्र भावितस्मर्तव्या। अपि च स्वप्नः नाम पूर्णतया कल्पना इति पूर्वस्मिन् वर्गे अहं दर्शितवान्। स्वप्नः नाम तत्र फिक्स् किमपि न भवति। स्वप्नस्वारस्यम् अहं पूर्णतया वर्णितवान्, पुनः डौट् सम्भवः एव नास्ति। संस्कारक्षयार्थं यादृशं दृश्यम् आवश्यकं, तादृशं दृश्यं चितिशक्तिः स्वयं निर्माति। तस्मात् किं भवति, कदाचित् अस्माकं वर्गे तेण्डुल्कर् अपि तिष्ठेत् स्वप्ने। तादृशं दृश्यम् आवश्यकं। तदा तेण्डुल्कर् अस्माभिः दृष्टा आसीत्, सा आकृति तत्र सूट् भवति, सूटेबल् अस्ति। तस्मात् किं करोति, जागृत संस्कार कोशात् तत् चित्रं कापि पेस्ट् कृत्वा आनीय अटैच् करोति, तेण्डुल्कर् वर्गे तिष्ठति। तस्मात् संस्कारक्षयः एव तत्र उद्दिष्टः विषयः, न चित्रमात्रम्। तस्मात् सर्वं फाल्तु फाल्तु दृश्यते अस्माकं दृष्ट्या, किमपि किमपि कृतं स्वप्ने इति। जागृत समये तु अभावितस्मर्तव्या। जागृत समये अभावितस्मर्त, भावितं नाम कल्पितम्, अभावितं नाम अकल्पितं नाम सहजं स्वाभाविकम्। सर्वाश्च एताः स्मृतयः, एताः सर्वाः स्मृतयः प्रमाण विपर्यय विकल्प निद्रा स्मृतीनाम् अनुभवात् प्रभवन्ति। सत्यम्। पंचानां वृत्तीनाम् अनुभवात् पुनः स्मृतिरेव सिद्धा भवति। एतदेव मया पूर्वमपि उक्तं। सर्वमेव ज्ञानम् अस्माकं यत्किञ्चित् ज्ञानं भवतु, सर्वमेव ज्ञानं स्मृत्याकारेणेव अन्ते तिष्ठति। स्मृत्याकारः यावत्पर्यन्तं सिद्धो न भवति तावत्पर्यन्तं तद् व्यर्थम्। तत्र कश्चित् न्यायः अस्ति, अन्धरज्जुन्यायः। तद् ज्ञायते वा? अन्धरज्जुन्यायः। रज्जोः निर्माणं कुर्वन्ति, अर्थात् एवं तन्तुद्वयम् अथवा त्रयं स्वीकुर्वन्ति। तन्तुद्वयं त्रयं स्वीकृत्य किं कुर्वन्ति? एवम् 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 एवं बन्धनं साधयन्ति। एवं कुर्वाणः किं कुर्वन्ति? स्वपृष्ठतः तत् प्रेषयति। एवं किञ्चित् करोति, एवं कृत्वा किञ्चित् पृष्ठतः स्थापयति, पुनः करोति पृष्ठतः करोति, पुनः करोति पृष्ठतः करोति। रज्जोः वृद्धिः पृष्ठतः दृश्यते। तत्र अन्धः किं कृतवान् अस्ति? अत्र आरंभे एका ग्रंथि गांठ बनाना चाहिए।
ग्रन्थिं निर्माय पुनः रज्जुबन्धनं क्रियते चेत् रज्जुबन्धनं सम्यक् भवति। यदि अत्र ग्रन्थिनिर्माणं न कृतमस्ति तर्हि रज्जुबन्धनं तत्र लूस् भवति, पुनः रज्जुः न भवति तदा। एवमेव अस्माभिः यत् अध्ययनं क्रियते, अनुभवः यः यः प्राप्यते, तस्य स्मृतिकोशे यदि सम्यक् स्थितिः न भवति, स्मृत्याकारेण अनुभवः यदि न तिष्ठति, तर्हि अनुभवः व्यर्थः, अध्ययनं व्यर्थं भवति। तस्मात् एषः पश्यतु, सर्वेषाम् अनुभवानां फलं स्मृतिः इति कारणात् स्मृतिम् अन्तिमवृत्तित्वेन गणयति। सर्वाश्च एताः स्मृतयः प्रमाण विपर्यय विकल्प निद्रा स्मृतीनाम् अनुभवात् प्रभवन्ति संभवन्ति। सर्वाश्च एताः वृत्तयः सुखदुःख मोहात्मिकाः। सत्य, सर्वाः स्मृतयः सुखात्मिकाः, दुःखात्मिकाः, मोहात्मिकाः। अर्थात् सर्वाः वृत्तयः सुखात्मिकाः एव, सर्वाः दुःखात्मिकाः एव इति नार्थः। अत्र यथा संख्यमन्वयः इत्युच्यते, याः स्मृतयः सन्ति तत्र त्रिविधाः एव स्मृतयः इत्यर्थः। काश्चन स्मृतयः सुखात्मिकाः, काश्चन दुःखात्मिकाः, काश्चन मोहात्मिकाः। मोहः अज्ञानमेव। सुख दुःख मोहात्मिकाः। सर्वाश्च एताः वृत्तयः, न स्मृतयः, वृत्तयः। चित्तवृत्तयः पञ्च इदानीं याः गणिताः सन्ति ताः सुख दुःख मोहात्मिकाः। सुख दुःख मोहानां लक्षणं किम्? इदानीं न उच्यते, समयः नास्ति इदानीं। कुत्र उच्यते? क्लेशेषु व्याख्येया। क्लेशस्य प्रतिपादनम् अग्रिमपादे अस्ति। तत्र सुखानुशयी रागः, दुःखानुशयी द्वेषः इत्येवं लक्षणं दर्शयति। तस्य किञ्चित् स्मरणम् एषः इदानीं भाष्यकार एव किञ्चित् ददाति। सुख दुःख मोहाश्च क्लेशेषु व्याख्येया। सुखानुशयी रागः, सुखानुगामी, सुखानुसारी, सुखम अनुसृत्य यः चलति सः सुखानुगामी, सुख अनुशयी, सुखम अनुशेते। फीलिंग तथा अनुशेते। अनुशेते नाम का अर्थः एवं गत्वा तिष्ठति, एवं गत्वा तिष्ठति। तत्र किञ्चित् पार्शियालिटी अस्ति तस्य, तस्मात् एवं तिष्ठति। सुखानुशयी रागः। अस्माकं रागः नाम का अर्थः? आसक्तिः। एतत् वस्तु मम अस्तु इत्याकारक बुद्धिः रागः इत्युच्यते। एतत् वस्तु मम मास्तु इति तिरस्कारात्मक बुद्धिः द्वेषः इत्युच्यते। तस्मात् दुःखानुशयी द्वेषः इति उक्तवान्। दुःखम् अनुसृत्य द्वेषः प्रवर्तते। एवं रागः द्वेषः द्वौ अपि सम्बन्धौ। सम्बन्धः अस्ति इति कथं ज्ञायते? यस्य सान्निध्ये, यस्य पदार्थस्य सान्निध्ये अस्माकं चित्ते भावस्य उत्पत्तिः, कस्यचित् वा भावस्य उत्पत्तिर्भवति चेत्, इरिटेशन् भवति चेत् मनसि, उद्वेगः भवति चेत् सम्बन्धः अस्ति इत्यर्थः। न भवति चेत् न सम्बन्धः। तस्मात् द्वेषोऽपि सम्बन्धः। शत्रवः किं कुर्वन्ति? शत्रुस्मरणमेव कुर्वन्तः तिष्ठन्ति। तत् शत्रोः नाम यदि श्रूयते तर्हि झटिति कः सः पश्यामि, एवं करोति नाम कः अर्थः? रिलेशन् अस्ति। द्वेषोऽपि सम्बन्धः। तस्मात् श्रीकृष्णेन रागद्वेषौ व्युदस्य च रागं द्वेषञ्च त्यक्त्वा
वस्तुतः रागद्वेषयोः स्थितिः कुत्र? इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ। इन्द्रियस्य तस्य अर्थस्य च मध्ये एव रागद्वेषयोर्व्यवस्था। पुरुषस्य अत्र सम्बन्धः नास्ति इति सः ज्ञापयति। सुखानुशयी रागः, दुःखानुशयी द्वेषः, मोहः पुनरविद्या। अविद्यायाः एव मोहः इति नाम। तस्मात् तत्र अविद्यायाः सूत्रमस्ति खलु, अनित्य अशुचि असुख अनात्मसु नित्य शुचि सुख आत्मख्यातिरविद्या। अर्थात एतत् किमुच्यते? मिसैडेंटिफिकेशन अथवा मिसअंडरस्टैंडिंग, तस्य अविद्या इति नाम। सः एव मोहः इत्युच्यते। तस्मात् मूढमते इत्यादौ एतदेव सेन्स् अस्ति। मूढमते भज गोविन्दं मूढमते। एताः सर्वाः वृत्तयः निरोद्धव्याः। पश्यन्तु कथं वदति शास्त्रकारः। प्रमाणवृत्तिः, प्रमाणरूपवृत्तिः, विपर्ययरूपवृत्तिः, विकल्पवृत्तिः, निद्रावृत्तिः, स्मृतिवृत्तिः इत्येताः पञ्चवृत्तयः अपि निरोद्धव्याः। यथार्थज्ञानमिति लोके यदस्माकं परिचितमस्ति तदपि ज्ञानं नावश्यकम् इत्यर्थः। निरोद्धव्याः ते। तर्हि निरोधस्य फलं किम्? आसां निरोधे, चित्तवृत्तीनां निरोधे कृते सति संप्रज्ञातो वा समाधिः भवति, असंप्रज्ञातो वा इति। चित्तवृत्तीनां निरोधः यदा क्रियते तदा संप्रज्ञातः अथवा असंप्रज्ञातः समाधिर्भवति इति। समाधिः तस्य फलम् इति वदति। चित्तवृत्तीनां निरोधस्य साक्षात् फलं नाम समाधिः। साक्षात् फलं तत्। परवर्ती फलं भिन्नं भिन्नम् अस्तु, साक्षात् फलं समाधिः। समाधिरपि द्विविधः, संप्रज्ञात समाधि, असंप्रज्ञात समाधि इति कृत्वा। महापुरुषाः निद्रात्यागं कुर्वन्ति। यदि अस्माकं मनसः इन्द्रियस्य च श्रमः तिष्ठति तदा विश्रान्तेः इच्छा चित्ते भवति। मनसः इन्द्रियस्य च श्रमः कदा भवति? मनः इन्द्रियद्वारा विषयम् अनुभवति चेत्, अनुभूतं धारयित्वा दुःखम् अनुभवति चेत्, उद्वेगम् अनुभवति चेत् चित्तस्य विश्रान्तेरावश्यकता भवति। विश्रान्तिं प्राप्तुं चित्तं न पारयति। तदा किं क्रियते? निद्रा इति पदार्थः आश्रयते। अनस्तेशियावत्। स्वाभाविकं नास्ति तत्। अन्यथा निद्रावश्यकता न भवति। श्रीधरस्वामिनः होराद्वयं शयितवन्तः रात्रौ। मम गुरुः तस्य नवमकक्षातः अन्तं यावत् स्वापं न कृतवान्। अस्माभिस्तु न दृष्टं। कदापि स्वापः न कृतः एवं इति कृत्वा स्वापः न कृतः। केनापि न दृष्टम् अद्यपर्यन्तम्। मध्यरात्रिकाले अपि अरण्ये एव सञ्चरति अथवा कृषिक्षेत्रे सञ्चारं करोति, निद्रां न करोति। निद्रा नाम तत् प्रारब्धकार्यमेव। तादृशं प्रारब्धमस्ति चेत् तादृशचित्तवृत्तिरुत्पद्यते। निद्रा अपि चित्तवृत्तिः एव। चित्तवृत्तेः मूलं किम् इत्युक्तवान्? संस्कारः इत्युक्तवान्। तथा जातीयकं संस्कारं संस्कारः स्मृतिम् आरभते अथवा वृत्तिम् आरभते। पूर्वम् आगतमासीत् खलु तत् संस्कारचक्रं
अनिशमावर्तते, वृत्तिसंस्कारचक्रम् अनिशमावर्तते, संस्कारात् वृत्तिः, वृत्तितः संस्कारः इति। अतः तादृशप्रारब्धक्षयः जातश्चेत् निद्रा न भवति। एवं सर्वाः वृत्तयः निरोद्धव्याः इति उक्तवान्। अस्य वर्णनं महाभारतेऽप्यस्ति। निद्रा न कामः क्रोधं भयं निद्रा पंचम श्वास उच्यते, एते दोषाः शरीरेषु वर्तन्ते सर्वदेहिनां। क्रोध कामः क्रोधः भयं निद्रा श्वासः एते योगिनः दोषाः। निद्रा अपि च श्वासः कथं वर्णयति सः? निद्रापि दोषः, यतोहि टैम् वेस्ट भवति, तमोगुण वृद्धिश्च जायते, बहु टैम् वेस्ट भवति निद्रा कारणात्। निद्रा इच्छया पुनः अन्य कार्यं त्यक्तं भवति। बहु टैम् वेस्ट बाल्यकालात् अवलोकयामश्चेत् मरणकालपर्यन्तं बाल्यकालादपि निद्रासमयम् आलोकयामश्चेत् बहु टैम् वेस्ट जातमस्ति। निद्रां कर्तुं न इच्छन्ति, तर्हि अत्र किं कर्तव्यम् इति चेत् सत्त्वसंसेवनात् निद्रां सत्त्वगुणवर्धनेन स्वापः त्यक्तुं शक्यः, निद्रा त्यक्तुं शक्या अस्ति इति महाभारते अस्ति। सत्त्वगुणसंसेवनं नाम कः अर्थः? सात्विकानाम् एव सेवनं, सात्विकस्य आहारस्य, सात्विकस्य विषयस्य, सात्विकस्य कार्यस्य सेवनेन सत्त्वगुणवृद्धिः, तमोगुणस्य क्षयः इति तत्र उक्तमस्ति। श्वासस्य जयः कथम् इति चेत् प्राणायामेन, न कुम्भकेन। कुम्भकं यदा भवति तदा श्वासः न भवति। श्वासः यावत्पर्यन्तं तिष्ठति तावत्पर्यन्तं चित्तस्य चलनम् अनिवार्यं, तत् केनापि रोद्धुं न शक्यते। श्वासस्य रोधः एव चित्तनिरोधः, एतत् प्रैक्टिकल भूमिकायां तथा श्वासनिरोधः चित्तनिरोधः एकमेव तत्। व्यासभाष्ये अग्रे अस्ति, यथा कुलटा स्त्री वेश्या स्त्री कुलस्त्रियम् अन्यथा अन्यथा बोधयित्वा अट्रैक्ट कृत्वा पातयति, यथा पातयति तद्वत् अत्रापि भवति। किमुक्तम् इदानीं मया पूर्वं? श्वासः चित्तं पातयति। श्वासः वेश्या स्त्री, चित्तं कुलवधू साध्वी स्त्री। किन्तु तत् सङ्गः क्रियते चेत् साध्वी स्त्री अपि किञ्चित् टिङ् टाङ् कर्तुं सिद्धा। तस्मात् श्वासस्य निरोधः कुम्भकम्। एतत् श्रीरामकृष्णादिभिरपि अन्ते तदेव उक्तं। परमभक्तिः क्रियते चेत् सहजकुम्भकं जायते इत्युच्यते। सहजकुम्भकम् आवश्यकम् अस्ति। कृत्रिमकुम्भकेन हार्ट् फेल् अपि स्यात्। कृत्रिमकुम्भकं न कर्तव्यं, सहजकुम्भकम्। कैश्चित् कृत्रिमकुम्भकं क्रियते खलु, एवं कृत्वा एवं न कर्तव्यम्। सहजकुम्भकम् इत्येव अस्ति। सहजकुम्भकं नाम स्वाभाविकं कुम्भकम्। एतत् केवलं शास्त्रस्थं नास्ति, एतत् प्रैक्टिकली अस्ति। सहजकुम्भकं यदा जातं तदा चित्तस्य चलनं न भवति। चित्तस्य चलने हेतुः श्वासः। तत्र श्वासः इति प्राणवृत्तिः अस्ति, तेन चित्तस्य चलनं। चित्तस्य चलनेन पुरुषस्य चलनम् इव, तदा पुरुषः शान्तः भूत्वा न तिष्ठति। तस्मात् चित्तस्य निरोधः शास्त्रे तात्पर्यतः उक्तः। यतो चित्तेन साकं पुरुषस्य अध्यासः। एवमत्र चित्तवृत्तीनां पञ्चानामपि लक्षणं दर्शितवान्। अपि च ताः वृत्तयः सम्पादयितुं न योग्याः, ते निरोद्धुं योग्याः।
संग्रहः न कर्तव्यः इति वदति। तस्मात् निग्रहः नाम कः अर्थः? मनो निग्रहः, इन्द्रिय निग्रह नाम कः अर्थः? यस्य चित्तवृत्तेः संख्या क्षीणा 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 भवति तस्य चित्तं कंट्रोल मध्ये अस्ति इति अर्थः। चित्तस्य कंट्रोल नाम एवं चित्तम् एवम् अस्ति, तद् एवं कृत्वा हे तिष्ठ इति कृत्वा कंट्रोलिंग नास्ति तत्। तादृशं चित्तं नावश्यकं। कुक्कुरवत्, कुक्कुरः इव चित्तस्य बन्धनं नास्ति। तर्हि चित्त पूर्णम् इदानीं सामान्य जनानां स्तरे किं भवति? सामान्य जनानां स्तरे चित्तस्य वृत्तिः एवम् उत्पद्यते। योगाभ्यासं यः सीरियस्ली आरब्धवान् अस्ति तस्य किञ्चित् समयानन्तरं एवं चित्तवृत्तिरुत्पद्यते। पश्यतु, अत्र बहु संख्या दृश्यते, अत्र संख्या न्यूना जाता। चित्तवृत्तेः अर्थात् तस्य आलोचनस्य क्षेत्रं न्यूनं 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 भवति। लिमिट् भवति, पुनः एवं परिपक्वस्य पुनः लिमिट् भवति। अत्यन्तपरिपक्वस्य बहु लिमिट् भवति। ईश्वरस्मरणम्, इदानीं स्नानं कर्तव्यं, भिक्षाटनं कर्तव्यम् इत्येवं काश्चन चित्तवृत्तयः मनसि सम्भवन्ति। तस्य चित्तं सम्यक् निगृहीतम् इत्यर्थः। तर्हि चित्तं नाम किं? वृत्तीनां राशिः। वृत्तीनां राशिः चित्तं। वृत्तिः वयं नास्ति इति कल्पयामश्चेत् चित्तमपि नास्ति, एतत् पक्का। चित्तस्य स्वयमस्तित्वं नास्ति, वृत्त्यात्मकेन चित्तस्य अस्तित्वं। वृत्त्यात्मकता यदि नास्ति तर्हि तत् लीयते, मूलकारणे लीयते। निद्रापर्यन्तं वृत्तिरेव। अस्तु, परम किं दर्शयति? पश्य, अभ्यासः अथ आसां निरोधे कः उपायः? प्रश्नः सम्यक् अस्ति। आसां वृत्तीनां निरोधे कर्तव्ये उपायः कः इति इदानीं जिज्ञासा भवति। यतोहि चित्तवृत्तयः निरोद्धव्या इत्युक्तवान्। निरोद्धव्याश्चेत् उपायः कः? अभ्यास वैराग्याभ्यां तन्निरोधः। अभ्यासेन वैराग्येण च तस्य अथवा तासां निरोधः, तन्निरोधः, तासां निरोधः। निरोधः नाम लयः। निरोध शब्दस्य अर्थः लयः। तत् प्रथमवर्गे एव अहं दर्शितवान्। निरोधो लयः। चित्तनदी नाम उभयतो वाहिनी इति किञ्चित् काव्यशैल्या वर्णयति। चित्तनामक नदी, चित्तमेव अत्र नदी, सा उभयतो वाहिनी अर्थात् द्विधा प्रवहति। एवमपि प्रवहति, एवमपि प्रवहति। उभयतः वाहिनी प्रवाहशीला प्रवहति। उभयतो वाहिनी। तर्हि वहति कल्याणाय, वहति पापाय च। वहति नाम प्रवहति, चलति। वहति कल्याणाय अर्थात कल्याण दिशि अपि चित्तं प्रवर्तते, चलति। पाप दिशि अपि चित्तं चलति। वहति पापाय, वहति कल्याणाय। कल्याणं नाम शुभं, पापं नाम अशुभम्। या तो कैवल्य प्राग्भारा विवेक विषय निम्ना सा कल्याणवहा। तर्हि कल्याण दिशि वाहिनी नदी का भवति इति चेत् कैवल्य प्राग्भारा। कैवल्य प्राग्भारा चित्तरूप नदी कल्याणवहा, कल्याण दिशि प्रवाहशीला अस्ति। कैवल्यं नाम मुक्तिः, मोक्षः। प्राग्भार नाम अभिमुखा। कैवल्याभिमुखी बुद्धि चित्त
बुद्धिः चित्तनदी योगशास्त्रे चित्तं बुद्धिः मनः इत्येतत् सर्वं समानतया प्रयुज्यते तत्र तथा भेदः नास्ति अद्वैतादिदर्शने अपि वस्तुतः तथैव तात्पर्यमस्ति सर्वं मन एव इति अन्ते उक्तमस्ति कामसंकल्पो विचिकित्सा श्रद्धा अश्रद्धा धृतिः अधृतिः ह्रीः ह्रीर्धीः इत्येतत् सर्वं मन एव एवमस्ति खलु छान्दोग्ये एवमेव तत् अत एव एकः उत्कृष्टः शब्दः अन्तःकरणं तत्र कन्फ्यूषन् एव नास्ति अन्तःकरणं करणं नाम उपकरणं साधनम् अन्तःकरणं नाम आन्तरिकं तत् अस्माकम् इंटर्नल् अस्ति अन्तःकरणं पुरुषस्य आन्तरिकं साधनं अन्तःकरणं बाह्यं साधनम् इन्द्रियं शरीरम् इत्येतत् सर्वं तत् बाह्यं साधनम् आन्तरिकं साधनं मनः कैवल्य प्राग्भारा नाम मोक्षाभिमुखी इत्यर्थः मोक्षाभिमुखी चित्तनदी सा कल्याणवहा इत्युच्यते कल्याणवहा नाम तत्र आत्मोद्धारः जायते आत्मोन्नतिर्जायते इति कारणात् तत्र कल्याणं कल्याणम् इति कथयन् अस्ति संसार प्राग्भारा न सत्यं विवेक विषय निम्ना इति शब्दः अस्ति नदी प्रवहति कुत्र इति चेत् निम्नस्थले निम्नस्थलं भवति तत्र जलं प्रवर्तते उन्नतस्थलं चेत् न प्रवर्तते जलं तर्हि अत्र चित्तरूप नद्याः निम्नस्थलं किम् इति चेत् वदति विवेक विषयः एव निम्नस्थलम् अस्याः अस्ति अर्थात् आत्मानात्म विवेकः यः अस्ति आत्मानात्म विवेकः एव निम्नदेशः इदानीम् अत्र एतत् जलं सम्यक् अत्र प्रवर्तते तत् काव्यात्मककल्पना संसार प्राग्भारा संसाराभिमुखी अविवेक विषय निम्ना आत्मानात्म विवेक राहित्यम अत्र निम्नस्थलम् आत्मानात्म विवेक अभाव आत्मानात्म विवेकाभाव रूपं दौर्बल्यमाश्रित्य अस्माकं चित्तं संसाराभिमुखं भवति सा पापवहा इत्युच्यते पापं प्रति प्रवहति इति पापवहा तत्र वैराग्येण विषयस्रोतः खिलीक्रियते वैराग्यं यदस्ति तेन विषयस्रोतः खिलीक्रियते खिलीक्रियते नाम रिक्तं क्रियते रिक्ती क्रियते खिलं नाम रिक्तम् इत्यर्थः खाली खाली वैराग्येण विषयस्रोतः सत्यम् विषयस्य स्रोतः कः इति चेत् अविवेकः विषयस्य स्रोतः विषयस्य स्रोतः रिक्तं भवति वैराग्येण यतोहि आत्मानात्म विवेकेन वैराग्यं यत् प्राप्तमस्ति तद् वैराग्यस्य फलम् एव अविवेकस्य नाशः अन्यथा ग्रहणं मनसि यत् कृतमस्ति तत् सर्वं नष्टं भवति वैराग्यबलेन वैराग्यस्य महत्त्वं किम् इति अहं प्रायः पूर्वस्मिन् वर्गे कदाचित् उक्तवान् अस्ति वैराग्यं नाम तत् मोस्ट मैच्योर्ड स्टेट पुरुषस्य अत्यंत परिपक्वः जनः विरक्तो भवति चाइल्डिश जनः वयं यथा स्मः तथा तिष्ठति
तदावश्यकम् एतदावश्यकं तत् कर्तव्यम् इति तिष्ठति चैल्डिश्. विरक्तः मैच्योर्ड. विवेकदर्शनाभ्यासेन विवेकस्रोतः उद्घाट्यते. अविवेकं सम्यक् नाशयित्वा परम् आत्मानात्मविवेकस्य पुनः पुनः अभ्यासः क्रियते चेत् विवेकप्रवाहः उत्पन्नो भवति, उद्घाट्यते, ओपन् भवति इत्यर्थः. इति उभयाधीनः चित्तवृत्तिनिरोधः. उभयाधीनः नाम तत्र अभ्यास वैराग्यरूप कार्यद्वयाधीनः अस्ति चित्तवृत्तीनां निरोधः. तर्हि चित्तवृत्तीनां निरोधस्य उपायद्वयम् अभ्यासः वैराग्यम् इति. तत्र व्याख्याग्रन्थेषु सम्यक् विवरणमप्यस्ति. अत्र विकल्पः नास्ति. अभ्यासेन अथवा वैराग्येण इति विकल्पः नास्ति. अभ्यास वित् वैराग्य एतत् त्यक्त्वा नास्ति. तस्मात् उभयाधीनः इत्युक्तवान्. एकतराधीनः इति नास्ति. एवम् अभ्यासः वैराग्यम् इत्येतद्द्वयम् यदस्ति तत् पूर्वकालादपि तथैव अस्ति. भारतीयानां दर्शनम् एवमेव अस्ति. गीताग्रन्थस्य श्लोकः अत्र प्रदत्तः अस्ति खलु. असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते. प्रसिद्धः सः श्लोकः. वैराग्यस्य बहु महत्त्वम् अस्ति. यत्न इदानीम् अत्र अभ्यासस्य लक्षणं वदति. तत्र स्थितौ यत्नोऽभ्यासः. एकैकस्यापि लक्षणम् इदानीं वदति. अभ्यासः वैराग्यम् इति आभ्यां द्वाभ्यां चित्तवृत्तीनां निरोधः शक्यः इत्युक्तवान्. तर्हि अभ्यासः नाम कीदृशः, कथं कर्तव्यः इति जिज्ञासायां वदति. तत्र स्थितौ यत्नः अभ्यासः. स्थितौ यत्नः. स्थितिः इति शब्दस्य अर्थं भाष्यकारः सम्यक् दर्शयति. अभ्यासः कः? यत्नः. यत्नः अभ्यासः. यत्नः कुत्र क्रियते? स्थितौ क्रियते. तर्हि स्थितिः नाम कः अर्थः? चित्तस्य औवृत्तिकस्य प्रशान्तवाहिता स्थितिः. औवृत्तिकं चित्तम्. औवृत्तिकं चित्तं नाम यथा मया इदानीं पूर्वं यथा पक्वः जायते तदा चित्तवृत्तिसङ्ख्या क्षीणा भवति. तस्मात् औवृत्तिकं चित्तं नाम साक्षात् कः अर्थः? वृत्तिरहितं चित्तं. वृत्तिशून्यं चित्तं. वृत्तिशून्यं चित्तं जगति न भवति. यदि वृत्तिशून्यत्वं जातं तर्हि लीयते. तर्हि नञः अनेकेषु अर्थेषु प्रयोगः अस्ति. तत्सादृश्यम् अभावश्च तदन्यत्वं तदल्पता अप्राशस्त्यं विरोधश्च नञर्थाः षट् प्रकीर्तिता. अनेकेषु अर्थेषु अस्ति. तस्मात् नञः अल्पार्थेऽपि प्रयोगः. दर्पणग्रन्थे आगतमासीत् खलु अल्पार्थे नञ् इति आक्षिप्तवान् आसीत्. अल्पार्थे नञ् प्रयोगः. अत्रापि तथा. अत्र अल्पार्थे नञ्. औवृत्तिकं चित्तं नाम अल्पवृत्तियुक्तं चित्तं. विरक्तः बहु स्वल्पम् आलोचयति, अधिकं नालोचयति. अस्माकम् आलोचना भिन्न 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 रीत्या आगच्छति. विरक्तस्य तथा नागच्छति. औवृत्तिकं तस्य चित्तम्. औवृत्तिकस्य चित्त अर्थात् अल्पवृत्तियुक्तस्य चित्तस्य प्रशान्तवाहिता भवति. प्रसन्नतया चलनं गतिः भवति. वृत्तिः अल्पा अस्ति इति कारणात् तत्र चित्तस्य एवं किमुच्यते जम्पिङ्ग् न भवति. प्रशान्तप्रवाहः भवति. प्रशान्तवाहिता प्रशान्तगतिः. तस्य स्थितिः इति नाम. स्थितिः नाम अत्र स्तम्भीभावः नास्ति, स्तब्धता नास्ति. प्रसन्नप्रवाहः स्थितिः. तदर्थः यत्नः
वीर्यम उत्साह, तदर्थः यत्नः अर्थात स्थितिफलकः यत्नः, स्थितिप्रयोजनकः यत्नः, स्थित्युत्पादकः यत्नः कृति यत्नः, तस्य वीर्यम उत्साहः इति नाम। वीर्यम नाम उत्साह इत्येव अर्थः। सत्यं, वीर्यम उत्साह। एतत् पूर्वं युष्माकं वर्गे अहं प्रायः उक्तवान् अस्मि। ओजःशक्तिः इत्युक्तवान्, ओजः। वीर्यम उत्साहः, सत्यं। स्थित्यर्थम उत्साहः वीर्यं बलम् आवश्यकमस्ति। तत्संपिपाद इषया तत्साधनानुष्ठानाभ्यासः स्थिति संपादनेच्छया प्रसन्न चित्त प्रवाह संपादन इच्छया तत्साधन अनुष्ठानं प्रसन्न चित्त साधनार्थं यत् शास्त्रे उक्तं तस्य अनुष्ठानम् अभ्यासः। तत्शब्दस्य दो अर्थौ। तत्संपिपादना नाम प्रशांत स्थिति संपिपाद ईशा, तत्साधनानुष्ठानं नाम स्थिति साधनानुष्ठानं। तर्हि वीर्यम् उत्साहः। देहे सप्त धातवः ये सन्ति, सप्त धातवः, तत्र प्रथमः कः अस्ति? धातवः सप्त सन्ति खलु। 1 2 3 4 5 6 7 सप्त धातवः। आहारः यदा जीर्णो जातः उदरे तस्य परिणतावस्था अंतरद्वारा एब्सॉर्ब भवति इत्युच्यते खलु। यदा एब्सॉर्ब भवति सा अवस्था रसः इत्युच्यते। रसः, रसानन्तरं रक्तं, रक्तं मांसं, ततः परं मेदः, अस्थि, मज्जा, शुक्रम। ते शुक्रम अंतिम धातु, शुक्रम वीर्यम। एतत् स्त्रीणां देहे आर्तवम् इत्युच्यते। स्त्रीणामपि देहे एतत् सम्भवत्येव, किन्तु आर्तवम् इत्युच्यते। एतत् वीर्यं यदा रक्षितं भवति तदा अस्य सूक्ष्मपरिणामः आरभ्यते। इदानीम् एतावत्पर्यन्तम् एतत् स्थूल अवस्था। स्थूल अवस्था अस्य रक्षणानन्तरम् उत्पद्यते ओजः। अन्यः अंशः अस्ति तेजः। तेजः कथम् उत्पद्यते इति चेत्, तेजः अस्माकं पित्थं यदस्ति, पित्थं, पित्तस्य 5 अवस्थाः सन्ति। जीरकपित्थं, रञ्जकपित्थं, भ्राजकपित्थं, आलोचकपित्थं, साधकपित्थम् इति। साधकपित्थं पित्तस्य अन्तिमावस्था, बुद्धेः ज्ञानसामर्थ्यं, तस्य पित्थम् इति नाम। तत् साधकपित्तं, तत् तेजः इत्युच्यते। तेजसः वृद्धिः कथं भवति इति चेत् आलोचनेन, अध्ययनेन, विवेचनेन तेजोवृद्धिर्भवति इत्यस्ति। बुद्धेः तेजशक्तेः वृद्धिः। ओजसा किं भवति? ओजः नाम धारणसामर्थ्यं। यत्किञ्चित् धारणसामर्थ्यम् ओजः। यथा कश्चित् माम् इदानीं तर्जयति, भवान् साक्षात् कुक्कुरः अस्ति इति मां तर्जयति, तदा अहं बहु इति करोमि चेत् धारणसामर्थ्यं नास्ति, नष्टमस्ति। किमपि न भवति चेत् धारणसामर्थ्यम् अस्ति। कश्चित् माम् इदानीम् एवं पुष् करोति, एवं, तदा अहं किञ्चित् एवं कृत्वा बैलेन्स् कृत्वा तिष्ठामि चेत् धारणसामर्थ्यम् अस्ति। किञ्चित् पुष् कृतम् एवं पतितः चेत् धारणसामर्थ्यं नास्ति। तर्हि ओजः नाम चित्तस्य धारणसामर्थ्यम्।
तेजः किं? तेजः नाम तत् ज्वलनसामर्थ्यं। ज्वलनं बहु डेञ्जर्, किन्तु हैण्डल् क्रियते चेत् बहु सम्यक् फलमस्ति। पंडिताः वयं किं कुर्मः? पंडिताः प्रायः अधिकाधिकाः अस्मादृशाः किं कुर्मः? तेजसः वृद्धिं कुर्वन्ति, तेजं बहु वर्धयन्ति, अध्ययनं कृत्वा बहु वृद्धिर्भवति, ओजः नास्ति। तर्हि किं भवति? महान्तम् अग्निम् अहम् आनीतवान्, किन्तु अग्निज्वालनार्थम् इन्धनं नास्ति। इन्धनव्यवस्था नास्ति चेत् अग्निः स्प्रेड् भूत्वा हस्तं दहति। केवल बुद्धेः वर्धनेन, केवल ज्ञानसामर्थ्यवर्धनेन फलं न भवति। सैड् इफेक्ट् किं भवति? सैड् इफेक्ट् भवति गर्वः, अभिमानः, कुटिलबुद्धिः, शास्त्रज्ञानं कलहार्थम् उपयुङ्क्ते यथा नैयायिकः। शास्त्रज्ञानं किमर्थं? मोक्षार्थमासीत्, किन्तु स्वकीर्त्यर्थम् इति मन्यते सः। एतत् सर्वं किम्? एतत् एब्सोल्युट्लि मिसअण्डर्स्टाण्डिङ्ग्। ही केनाट् हैण्डल् हिस् नॉलेज। अरे पानार्थं दुग्धमस्ति, हस्तप्रक्षालनार्थं दुग्धं न। तर्हि किं? धारणा सामर्थ्यं नास्ति। यत् ज्ञानम् आगतम् इति मन्यते, महान् तार्किकः। तर्हि कः अर्थः? तस्य ज्ञानं हैण्डल् कर्तुं न पारयति। न पारयति नाम अत्र असामर्थ्यं किम्? ओजःशक्तेः अभावः। ओजः नास्ति, तस्मात् उचिते कार्ये उपयोक्तुं न पारयति। आलोचयन्तु इदानीं। ज्ञानं नाम कथञ्चित् न वर्धनीयं, पूर्वं धारणसामर्थ्यम् आवश्यकं, तदा सम्यक् यूसेज् भवति। सुश्रुतसंहिता इति ग्रन्थः अस्ति, पठन्तु, ज्ञायते तत्सर्वम्। तद् वीर्यं, योगमार्गे वीर्यं विना, धारणसामर्थ्यं विना किमपि कर्तुं न पारयति योगी। तो योगी यत् करोति तत्र बॉडी मध्ये हीट एव उत्पद्यते, हीट, घर्मः। यदा बुद्धिकार्यं करोति घर्मः जायते। तस्मात् वृद्धानां वाक्यमस्ति, यः बहु चिन्तयति, बहु आलोचयति, बहु चिन्तनं करोति, तस्य केशः पतति। बहु चिन्तनमग्नः, आलोचनं बहु करोति। हीट। अस्तु।